अभिवादये अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अग्रिमवंशक्रमम् आलक्ष्य परिष्कारसम्बद्धां प्रशासनस्य प्रतिबद्धतां प्राख्यापयत्। असौ उक्तवान् विकसितभारतस्य कृते क्वाण्टम् इत्येतत् सम्बद्धस्य प्रविधेः शिखरस्पर्शनं यावत् परिष्कारकार्याणि विधेयानि अस्माभिः इति। दिल्ली विधानसभायां द्विदिवसीयस्य ऑल इंडिया स्पीकर कॉन्फ्रेंस इत्याख्यस्य विशिष्टस्य सम्मेलनस्य आयोजनम् अद्य प्रभृति। सम्मेलनस्य एतस्य गृहमन्त्री अमित शाहः कुर्यात् समुद्घाटनम्। फिजी देशस्य प्रधानमन्त्री सिटिवेनी लिगामा-मादा राबुका इत्यसौ अद्य प्रभृति भारतस्य त्रिदिवसीययात्रायां श्वः प्रधानमन्त्रिणं मोदिनं सम्मिल्य द्विपक्षस्तरीयं संवादं साधयिष्यति असौ। उत्तराखण्ड राज्यस्य थराली क्षेत्रे मेघस्फोटेन जनद्वयस्य मृत्युं समेत्य 11 जनाः आहताः। सेना तावत् साहाय्यसमुद्धारकार्यार्थं सर्वथा तत्र तत्परा। मुख्यमन्त्री धामी इत्यसौ पीडितेभ्यः 5 लाख रूप्यकाणां साहाय्यराशिं समुद्घुष्टवान्। अथ क्रीडावार्तासु पदकन्दुकक्रीडायां नॉर्थ ईस्ट यूनाइटेड इत्येतेन दलेन द्वितीयवारं डूरण्ड कप इत्याख्या प्रतियोगिता जिता। निर्णायके द्वन्द्वे डायमण्ड हार्बर इत्येतद्दलं 6-1 इति गोलाङ्कान्तरालेन पराजितवत् नॉर्थ ईस्ट यूनाइटेड इति दलम्। साम्प्रतं वार्ताः विस्तृतीकृताः। प्रधानमन्त्री नरेन्द्र मोदी अग्रिमवंशक्रमम् आलक्ष्य परिष्कारसम्बद्धां प्रशासनस्य प्रतिबद्धतां सविशेषं प्राख्यापयत्। असौ उक्तवान् यत् विकसितभारतस्य कृते अस्माभिः क्वाण्टम् इत्येतत् सम्बद्धस्य प्रविधेः शिखरस्पर्शनं यावत् परिष्कारकार्याणि सर्वक्षेत्रसम्बद्धानि विधेयानि इति। तावत् राष्ट्रियान्तरिक्षदिवसावसरे प्रधानमन्त्री नरेन्द्र मोदी अन्तरिक्षविज्ञानस्य क्षेत्रे देशेन समधिगतोपलब्धीनां प्रशंसां कृतवान्। अस्मिन् अवसरे प्रधानमन्त्री दृश्यांकनमेकं संविभाजितवान्। तत्र तेन कथितं यत् प्रशासनम् अन्तरिक्षक्षेत्रस्य सततविकासाय कार्यं निष्पादयति। तदनु प्रधानमन्त्री गगनयानस्य अथ भारते अन्तरिक्षकेन्द्रस्य स्थापनाविषये अपि सन्दिष्टवान्। तावत् प्रधानमन्त्री अन्तरिक्षविज्ञाने प्रशासनेतरक्षेत्राणां सहभागिताम् अपि विशिष्य उल्लिखितवान्। दिल्ली विधानसभायां द्विदिवसीयस्य ऑल इंडिया स्पीकर कॉन्फ्रेंस इत्याख्यस्य विशिष्टस्य सम्मेलनस्य आयोजनम् अद्य प्रभृति जायेत। तावत् सम्मेलनस्य एतस्य गृहमन्त्री अमित शाहः समुद्घाटनं कुर्यात् इति विशेषः। फिजी देशस्य प्रधानमन्त्री सिटिवेनी लिगामा-मादा राबुका इत्यसौ अद्य प्रभृति भारतस्य त्रिदिवसीययात्रायाम् अस्ति। श्वः प्रधानमन्त्रिणं नरेन्द्र मोदिनं सम्मिल्य द्विपक्षस्तरीयं संवादमपि असौ साधयिष्यति। अभ्यन्तरजालीयद्यूतक्रीडासम्बद्धं विधेयकं संसदा सद्यः एव अभ्युपगतं। परं ध्यानास्पदं यत् सर्वथा अभ्युपगतस्य विधेयकस्य एकदिवसानन्तरमेव कर्णाटकराज्यस्य कांग्रेसदलीयः विधायकः एतेन सङ्कटाकुलः जातः। प्रवर्तननिदेशालयेन एतस्मिन् सन्दर्भे तावत् विधायकः केसी वीरेन्द्र इत्यसौ अवैधरूपेण ऑनलाइन ऑफलाइन इत्येतयोः माध्यमेन द्यूतक्रीडासम्बद्धे प्रकरणे गङ्गटोकतः असौ निगडितः। तस्य पार्श्वे भूयोऽपि 12 कोटि रूप्यकाणि समधिगतानि, यत्र 1 कोटि परिमिताः वैदेशिकमुद्राः अपि सम्मिलिताः। ध्यातव्यमस्ति यत् धनशोधनप्रकरणे अगस्ट मासस्य 22 दिनाङ्के तस्य आवासं समेत्य अपरेषु अपि 16 स्थानेषु निदेशालयेन सहसान्वीक्षणं विहितम्। एतस्मिन्नेव प्रकरणे सिक्किमराज्यसम्बद्धः विधायकः वीरेन्द्र पप्पी इत्यसौ तस्य च चालकः केसी तिप्पेस्वामी इत्यसौ अपि प्रवर्तननिदेशालयस्य बेङ्गलूरु क्षेत्रं प्रति नीतौ। अन्वेषणकार्ये स्पष्टं जातं यत् एतत् आरोपिद्वयमपि अभ्यन्तरजालीयद्यूतक्रीडा प्रकरणे संलिप्तम् इति।
विदेशमन्त्री डॉक्टर एस जयशंकरः आङ्ग्लभाषायाः दैनन्दिनवार्तापत्रेण आयोजिते वर्ल्ड लीडर्स फोरम इत्येतस्मिन् विशिष्टे मञ्चे SCO इत्यस्य नाम शंघाई सहयोग संघटनस्य आगामि उपवेशनमालक्ष्य उक्तवान् यत् एतस्मिन् उपवेशने आतङ्कवादव्यापारसदृशेषु गम्भीरेषु वैश्विकप्रकरणेषु प्रभावशालिनी चर्चा विधास्यते। तावत् विदेशमन्त्री डॉक्टर एस जयशंकरः कथितवान् यत् ब्रिक्स स्क्वाड इत्येतयोः मञ्चयोः भिन्नप्रकृतिकं परम् अत्यन्तं महत्त्वमस्ति। ब्रिक्स इत्याख्यः समूहः सर्वदा स्वकीये एव स्थाने अस्ति, अथ यदा च अस्माभिः क्वाड इति समूहः निर्मितः तदा न कथमपि ब्रिक्स इति समूहः ततः दूरे तिष्ठति। वस्तुतः यथा यथा क्वाड इत्याख्यः समूहः संवर्धितः, ब्रिक्स इत्याख्यः समूहः अपि अग्रे संवर्धितः इति अस्माभिः ज्ञायते। उभयोः समूहयोः विषयाः प्रसङ्गाः वा भिन्नाः, अतः ब्रिक्स क्वाड इत्येतत् समूहद्वयं स्वप्रकृतिमयत्वमेव स्पष्टयति इति सुनिश्चितम्। ऐषमः इकोनॉमिक टाइम्स वर्ल्ड लीडर्स फोरम इत्येतस्मिन् प्रसिद्धे मञ्चे तावत् नेतृणां मञ्चे विदेशमन्त्री डॉक्टर एस जयशंकरः अवदत् यत् भारत संयुक्त राज्य अमेरिका देशयोः मध्ये वाणिज्यपरकवार्ता सम्प्रति अपि प्रचलति, परम् एतस्मिन् सन्दर्भे अस्माकं सीमाः सन्ति। तेन उक्तं यत् उभयोः देशयोः मध्ये संवादः बाधितः अस्ति, परं परस्परं जनाः संवादं कुर्वन्ति एव। उत्तराखंड राज्यस्य थराली क्षेत्रे मेघस्फोटेन जनद्वयस्य मृत्युं समेत्य 11 जनाः आहताः सन्ति इति संसूच्यते। तावत् भारतीय सेना साहाय्यसमुद्धारकार्यार्थं तत्र सर्वथा तत्परा आलक्ष्यते। एतस्मिन् क्रमे मुख्यमंत्री पुष्कर सिंह धामी इत्यसौ अपि पीडितेभ्यः 5 लाख रूप्यकाणां साहाय्यराशिं समुद्घुष्टवान् अस्ति। दिल्ल्याः राष्ट्रीय राजधानी क्षेत्रस्य च कुक्कुरानुरागिणः महनीयं जयं प्राप्तवन्तः। ध्येयास्पदं यत् उच्चतमन्यायालयेन दिल्ली राष्ट्रीय राजधानी क्षेत्रयोः इत्वरान् आक्रमकान् च कुक्कुरान् आलक्ष्य प्राग्वर्तिनं स्वकम् आदेशं परिवर्त्य अचिरादेव नूतनः मध्यावधिकः आदेशः श्रावितः अस्ति। अधुना नूतननिर्णयानुसारेण गृहीतान् विधिसम्बद्धान् इत्वरान् वा कुक्कुरान् सूच्यौषधीकरणात् पश्चात् पुनः तस्मिन् स्थाने प्रेषयितुम् आदेशः दत्तः अस्ति, यतः एते कुक्कुराः गृहीताः आसन्। तावत् उच्चतमन्यायालयेन स्पष्टीकृतं यत् रेबीज इत्येतेन रोगेण ग्रस्ताः आक्रामकाः च कुक्कुराः न मुक्ताः भविष्यन्ति इति। अथ यदि कश्चिदपि एतस्मिन् विषये बाधकः भवति तर्हि तस्य विरुद्धं काठोर्येण व्यवहरिष्यते। उच्चतमन्यायालयेन विनिर्दिष्टं यत् सार्वजनिकस्थानेषु कुक्कुरेभ्यः भोजनप्रदानं निषिद्धमस्ति। यदि कश्चन अपि एवं करिष्यति तर्हि तस्य विरुद्धं विध्यनुगुणं सापेक्षं व्यवहरिष्यते। स्वके निर्णये नवे एतस्मिन् उच्चतमन्यायालयः निरदिशत् यत् नगरपालिकाधिकारिणः इत्वराणां कुक्कुराणां कृते समर्पितानि आहारप्रापणस्थानानि निर्मातुमर्हन्ति। उच्चतमन्यायालयेन तावत् एतस्य आदेशस्य व्याप्तिः अपि विस्तारिता। साम्प्रतम् एषः आदेशः सम्पूर्णे एव देशे प्रवर्तितः स्यात् इति अवधातव्यं तथ्यम्। राष्ट्रीय स्वयंसेवक संघस्य स्थापनायाः शतवर्षसम्पूर्त्युत्सवः समायोक्ष्यमाणायाः वार्षिकोत्सवभूतायाः विजयादशम्याः नाम अक्टोबर् मासस्य 2 दिनाङ्के महाराष्ट्रस्य नागपुरे समनुष्ठास्यते। एतस्मिन् कार्यक्रमे प्राक्तनः राष्ट्रपतिः डॉक्टर रामनाथ कोविन्दः मुख्यातिथित्वेन आमन्त्रितः जातः। अपरत्र राष्ट्रीय स्वयंसेवक संघ प्रमुखः डॉक्टर मोहन भागवतः कार्यक्रमावधौ मुख्यभाषणं विधास्यति। अवधेयं यत् एतद्धि आयोजनं संघस्य शताब्दी सम्पूर्तिपरस्य एतस्य वर्षस्य शुभारम्भात्मकः प्रमुखकार्यक्रमः सेत्स्यति इति। संस्कृतभारत्याः पंजाब प्रान्तस्य नवदेहली स्थितस्य केन्द्रीय संस्कृत विश्वविद्यालयस्य अथ पटियाला स्थितस्य पंजाबी विश्वविद्यालयस्य संस्कृतपालिविभागस्य संयुक्ते तत्त्वावधाने नातिचिरमेव 2 दिवसीया संस्कृतविचारगोष्ठी आयोजिता। एतस्याः गोष्ठ्याः उद्घाटनं पञ्जाबराज्यस्य राज्यपालः गुलाबचन्द कटारिया इत्येषः कृतवान्। अत्रान्तरे नवदिल्लीस्थितस्य केन्द्रीय संस्कृतविश्वविद्यालयस्य कुलपतिः प्रोफेसर श्रीनिवास वर्खेडीवर्यः, पटियाला स्थितस्य पंजाबी विश्वविद्यालयस्य कुलपतिः प्रोफेसर जगदीप सिंहः, संस्कृतभारत्याः राष्ट्रीय सहसंघटनमन्त्री जयप्रकाश गौतमः अथ अन्ये अपि अनेके गणमान्याः शोधार्थिनः विद्यार्थिनः च उपस्थिताः अभवन्। संगोष्ठीं सम्बोधयन् पञ्जाबराज्यस्य राज्यपालः गुलाबचन्द कटारिया इत्येषः उक्तवान् यत् अस्माकं कृते संस्कारैः संस्कृत्या परम्पराभिः योक्तुं संस्कृतं सर्वथा आवश्यकम्। असौ संस्कृतभारत्याः कार्यजातम् अथ संस्कृतभाषायाः अध्ययनस्य आवश्यकतां सविशेषमत्र प्रकाशितवान्। संस्कृत भारती ने जब से काम प्रारंभ किया है
तब से धीरे धीरे सभी प्रांतों में संस्कृत का जो पाठन पहले नहीं हो पाया वो धीरे धीरे उसमें बढ़ रहा है। और संस्कृत का पढ़ना भारत के विकास के लिए एक तरह से माइलस्टोन का काम करता है, क्योंकि सारा अतीत भारत का और सारा विकास जो अतीत में था, भारत सोने की चिड़िया कहलाती थी। भारत जो है ना, वो राम के समय में भी जो जिस प्रकार का विमान का वर्णन आता है, या मतलब अतीत में संस्कृत बहुत ही शक्तिशाली थी। और हमारे जितने भी धार्मिक ग्रंथ बने हैं वो संस्कृत है। और सौभाग्य यह है कि संस्कृत का अगर जन्म कहीं हुआ, सिंधु संस्कृति का जन्म कहीं हुआ, वो धरती यही है। तावत् राज्यपालः गुलाबचन्द्र कटारिया इत्येषः इतोपि उक्तवान् यत् भारतप्रशासनपक्षतः संस्कृतस्य संवर्धनाय बृहत्तमस्तरे कार्याणि विधीयमानानि सन्ति। भारत सरकार ने अपने बजट का बहुत बड़ा भाग संस्कृत को विकास के लिए, केवल 500 करोड़ रुपया तो उन्होंने जो पांडुलिपियां हैं उनका डिजिटाइजेशन करना, उनको वापस प्रिजर्व करना, लेखन करने वाले लोगों को प्रोत्साहित करना, संस्कृत विद्वानों का सम्मान करना, संस्कृत विश्वविद्यालय में एक विषय के रूप में स्टार्ट हो, उसके लिए तरह तरह की सहायता और सहयोग राशि दी है। पढ़ने वाले बच्चों को भी वजीफा दे करके संस्कृत की तरफ आकर्षित कर रहे हैं, ताकि संस्कृत में भारत का जो अतीत का ज्ञान है उसके बारे में हमारे बच्चे पढ़ करके ज़्यादा से ज़्यादा अन्वेषण कर सकें। संगोष्ठ्यां स्वीयं मुख्यं वक्तव्यं प्रकाशयन् संस्कृतभारत्याः राष्ट्रीयसङ्घटनमन्त्री जयप्रकाश गौतमः पञ्जाबराज्ये संस्कृतस्य वर्तमानदशाः दिशश्च सर्वेषां पुरतः उपस्थापितवान्। तावत् कार्यक्रमे अध्यक्षीयं वक्तव्यं प्रकाशयन् प्रोफेसर श्रीनिवास वर्खेडिवर्यः उक्तवान् यत् भारतस्य परिज्ञानं संस्कृतमस्ति। पञ्जाबदेशः सप्तसिन्धूनां देशः न तु केवलं पञ्चानामेव। तत्रैव सत्रस्य अन्ते पटियालास्थितस्य पञ्जाबी इत्येतस्य विश्वविद्यालयस्य कुलपतिना उक्तं यत् संस्कृतभाषायां भारतीयसंस्कृतिगताः अनेके ग्रन्थाः लिखितं गताः। स्वीयां संस्कृतिं सम्भालयितुम् अस्माकं विश्वविद्यालयः तावत् कटिबद्धः अस्ति। सम्पूर्णानंद संस्कृत विश्वविद्यालयस्य पूर्वकुलपतेः अथ साम्प्रतं रामटेकस्थ कविकुलगुरु कालिदास संस्कृत विश्वविद्यालयस्य च कुलपतित्वं निभालयतः प्रोफेसर हरिराम त्रिपाठीवर्यस्य स्वधर्मपत्न्या सह नागपुरतः कुशीनगरं यावत् गमनकाले ह्यः प्रातः दौर्भाग्यात् मार्गदुर्घटनायां निधनं जातम्। तस्य आकस्मिक मृत्युवृत्तं श्रुत्वा तत्परिवारसहितं सम्पूर्णमपि संस्कृतजगत् स्तब्धं दुःखितं च। प्रोफेसर हरिराम त्रिपाठीवर्यस्य जन्म उत्तरप्रदेशस्य कुशीनगरजनपदस्य चकिया ग्रामे 66-19-तमे वर्षे जातम्। देवर्य प्रियाः वीक्षकाः स्मरेयुः एव भवन्तः यत् संस्कृतसंवलितस्य साप्ताहिकस्य वार्तावलीति कार्यक्रमस्य पुनः प्रसारणम् अद्य प्रातः 7:30 भवेत्। पश्यन्तु एतत् सम्बद्धं हि प्रचारचलच्चित्रम् एतत्। स्वचेष्टितान्येव नरं नयन्ति संस्कृत पंजाबी से अलग नहीं है और पंजाबी संस्कृत से अलग नहीं है, या यूं भी कह सकते हैं हम लोग संस्कृत का प्रभाव पंजाबी के ऊपर स्पष्ट रूप से दिखाई देता है। श्री लक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।